श्रुतवन्तो वा? कश्चित् कान्ता पूर्वपक्षन्यायः इति न श्रुतवन्तो वा? तर्हि बहु समीचीनम्। कश्चन विद्वान् आसीत्, सः छात्रान् उपवेश्य अहमिदानीं पाठयामि किञ्चित् व्याकरणादिकं बोधितवान् आसीत्। अनन्तरं सः विशेष्यभावं सर्वं पाठितवान् आसीत्। तदनन्तरं सः पाठयामि इति आरम्भं कृतवान्। कश्चित् कान्ता विरह गुरुणा इति आरब्धः। छात्रः झटिति उत्थाय, महोदय कश्चित् कान्ता इति कथं भवति? कश्चित् कान्ता इति उक्तवान् किल? कान्ता इति शब्दः स्त्रीलिङ्गः, कश्चित् इति कश्चित् कान्ता इति कथं भवति? प्रथमवाक्य कथनसमये एव कश्चित् कान्ता इति कथं भवति प्रश्नः कृतवान्। एषः न्यायः उच्यते कश्चित् कान्ता पूर्वपक्षन्यायः इति कथ्यते। किमर्थम् उक्तवान् इत्युक्ते भवद्भिः कश्चित् कान्ता पूर्वपक्षन्यायः न करणीयः। अहम् इदानीं प्रथमं यद् वदामि पञ्चतन्त्रे यथा अस्ति तथा वदामि। केवलं मम तात्पर्यम्। अनन्तरं प्रश्नान् पृच्छन्ति, यत् प्रष्टुमिच्छन्ति प्रष्टुमर्हन्ति। दाक्षिणात्ये जनपदे महिलारोप्यं नाम नगरम् आसीत्। नगरस्य समीपे एकं महत् अरण्यमस्ति। तस्मिन् अरण्ये एकः वटवृक्षः अस्ति। सः विशालः वृक्षः, तस्य शाखाः सन्ति, सर्वत्र व्याप्ताः सन्ति शाखाः। सूर्यस्य किरणाः साक्षात् अन्तः आगन्तुं न शक्नुवन्ति, तथा उत्तमा छाया ततः प्राप्यते। तस्मिन् वृक्षे बहवः पक्षिणः निवासं कुर्वन्ति, कपयः वासं कुर्वन्ति, मृगाः अपि तदा तदा आगत्य तत्र आश्रयं प्राप्नुवन्ति। पथिकजनाः ये तेन मार्गेण गच्छन्ति श्रान्ताः भवन्ति चेत् वृक्षस्य अधः आगत्य उपविशन्ति, विश्रान्तिं स्वीकुर्वन्ति, अनन्तरं गच्छन्ति। सः वृक्षः एवं लोकोपकारं कुर्वन् आसीत्। तस्मिन् वृक्षे कश्चित् काकः निवासं करोति। तस्य काकस्य नाम अस्ति लघुपतनकः। सः तत्र सुखेन वासं कुर्वन् आसीत्। एकस्मिन् दिने प्रातःकालसमयः लघुपतनकः उत्थितवान्, बहिः आगतवान्। सः चिन्तयति आहार अन्वेषणार्थं गच्छामि इति चिन्तयित्वा किञ्चित् दूरं गतवान्। तावति काले सः पश्यति पुरतः कश्चन मनुष्यः आगच्छन् अस्ति। सः मनुष्यः दर्शनेन भयङ्करः अस्ति। दीर्घाः केशाः सन्ति, नेत्रे रक्ते स्तः, हस्ते जालमस्ति, अन्यस्मिन् हस्ते तण्डुलाः सन्ति। सः वेगेन आगच्छन् अस्ति, दण्डः अपि अस्ति तस्य हस्ते। तं दृष्ट्वा लघुपतनकः चिन्तितवान्, निश्चयेन एषः इदानीं मम वासभूतं वृक्षं गच्छति, तस्य समीपं गच्छति, तत्र गत्वा तण्डुलान् प्रक्षिपति, जालं प्रसारयति। वृक्षे बहवः पक्षिणः सन्ति, ते मुग्धाः, किमपि न जानन्ति। तण्डुलान् दृष्ट्वा आनन्देन आहारः लब्धः
इति समीपम् आगच्छन्ते बद्धाः भविष्यन्ति। एवं चिन्तयित्वा सः लघुपतनकः झटिति प्रत्यागतवान्। प्रत्यागत्य स्ववृक्षे स्थितान् सर्वान् पक्षिणः बोधितवान्। इदानीं कश्चन व्याघ्रः आगच्छति, तण्डुलान् क्षिपति, जालं प्रसारयति। ते तण्डुलाः हालाहलसदृशाः इति स्मर्तव्यम्। हालाहलं खादति चेत् कश्चन किं भवति, तस्य मृत्युः भविष्यति। अतः यदि तं तण्डुलं भवन्तः खादिष्यन्ति तर्हि निश्चयेन म्रियन्ते, जागरूकाः भवन्तु इति लघुपतनकः वदति। तावता एव सः व्याधः समीपमागतवान्। सिन्धुवारसदृशान् तण्डुलकणान् तत्र प्रसारितवान्। तदनन्तरं जालं प्रसारितवान्। स्वयं च किञ्चित् दूरं गत्वा वृक्षस्य पृष्ठतः, अन्यस्य वृक्षस्य पृष्ठतः स्थितवान्। सः अपि अस्ति चेत् पक्षिणः न गच्छन्ति किल, अतः सः दूरं गत्वा तत्र स्थितवान्। 5 निमेषातीताः तस्य वृक्षस्य पक्षिणः सर्वे पश्यन्तः सन्ति, तण्डुलाः सन्ति। गन्तव्यं गन्तव्यम् इति इच्छा भवति, किन्तु एषः काकः उक्तवान् अस्ति, अतः न गन्तव्यम् इति कष्टेन कथमपि आत्मसंयमं कृत्वा तथैव उपविष्टवान्। तावत् काले कश्चन कपोतराजः तत्र आगच्छति। तस्य नाम चित्रग्रीवः। अतीव सुन्दरः कपोतः सः। तस्य कण्ठे चित्राः वर्णाः सन्ति। चित्रग्रीवः सपरिवारम् आगच्छति। तस्य परिवारे प्रायः 1000 कपोताः सन्ति। परिवारेण सह कपोतः आगच्छति। सोऽपि आहार अन्वेषणार्थमेव प्रस्थितवान् आसीत्। यदा एतस्य वृक्षस्य समीपम् आगच्छति, पश्यति तण्डुलाः सन्ति। झटिति तस्य अनुचराः सर्वे कपोताः गत्वा तत्र पतन्ति। एषः अपि चित्रग्रीवः अपि गत्वा पतति। अनुक्षणं ते सर्वेपि बद्धाः भवन्ति। जाले बद्धाः भवन्ति सर्वेपि कपोताः। इदानीं ते कपोताः परस्परं निन्दन्ति। एकः वदति, अहो मूर्ख, भवतः कारणात् अहम् आगतवान्। अन्यः वदति, भवान् न दृष्टवान्। परस्परं वदन्ति, किन्तु सर्वे तु बद्धाः एव। किं करणीयं? कोलाहलं कुर्वन्तः तिष्ठन्ति। व्याधः दूरतः दृष्टवान्, महान् सन्तोषः जातः। अद्य बहवः पक्षिणः लब्धाः इति चिन्तयित्वा सः लगुडं गृहीत्वा, दण्डं गृहीत्वा समीपम् आगतवान्। एकैकं कपोतं ताडयित्वा मारयित्वा सङ्गृह्य नयामि इति चिन्तयित्वा आगतवान्। सः इतोपि समीपं न आगतवान्। सर्वे कपोताः भीताः अभवन्। तदा चित्रग्रीवः उक्तवान्, भयं न अनुभवन्तु, चिन्ता करणीया नास्ति। एकम् उपायं कुर्मः। अहं यदा सङ्केतं करोमि तदा अनुक्षणं वयं सर्वेपि मिलित्वा उड्डयनं कुर्मः। जालसहितमेव वयम् उड्डयनं कुर्मः। किन्तु जागरूकाः भवन्तु। झटिति समाने समये सर्वैरपि उड्डयनं करणीयम्। कोऽपि विलम्बं करोति चेत् सर्वेषां पतनं भविष्यति। एवम् उक्तवान्। सर्वे कपोताः अङ्गीकृतवन्तः। ते सन्नद्धाः अभवन्। व्याधः समीपम् आगच्छन्नेव आसीत्। यदा समीपम् आगतवान् तावति काले एते सर्वे कपोताः जालसहितमेव उड्डीय आकाशं गताः। उपरि गताः।
व्याधः दृष्टवान्, क्षणं यावत् चिन्तितवान्, अहो सर्वे कपोताः जालसहितमेव गच्छन्तः सन्ति, किं करवाणि? स पुनः चिन्तितवान्, चिन्ता करणीया नास्ति, कियत् दूरं गच्छन्ति एते कपोताः? किञ्चित् कालानन्तरं किं कुर्वन्ति? परस्परं विवादं कुर्वन्ति एव। यदि परस्परं विवदन्ते, कलहं कुर्वन्ति, अनुक्षणं पतन्ति एव। अतः अनुसरणं करिष्यामि, किञ्चित् दूरं गमिष्यामि, तदा पतिष्यन्ति, तदा ग्रहीष्यामि इति चिन्तयित्वा व्याधः तेषां पृष्ठतः धावति। किन्तु एते कपोताः परस्परं कलहं न कृतवन्तः एव। सर्वे मिलित्वा एकबुद्ध्या एव चिन्तयन्तः अग्रे गतवन्तः। तदनन्तरं चित्रग्रीवः महिलारोप्य नगरस्य अन्यां दिशं गतवान्, अन्यं भागं गतवान्। तत्र तस्य मित्रं हिरण्यकः नाम मूषकः निवसति। मूषकस्य बिलम् अस्ति, बिलस्य समीपं गतवान्, परिवारजनान् उक्तवान्, चिन्ता करणीया नास्ति, मम सुहृत् मित्रं हिरण्यकः अस्ति, सः सर्वेषाम् अस्माकं रक्षणं करिष्यति, बन्धविमुक्तान् करिष्यति इति उक्तवान्। ते सर्वे गतवन्तः, जालसहितमेव तत्र समीपे अवतीर्णाः अभवन्। तदनन्तरं चित्रग्रीवः हिरण्यकम् आहूतवान्, भोः हिरण्यक मित्र आगच्छतु, अस्मान् बन्धविमुक्तान् करोतु। हिरण्यकः लघु प्राणी अस्ति, लघु पशु अस्ति, सः नाम मूषकः, किन्तु सः अतीव बुद्धिमान् अस्ति। सः यः कोऽपि आगच्छति चेत् झटिति सः बहिः नागच्छति, सः बिलस्य अन्तः एव स्थितवान् अस्ति। ततः एव उक्तवान्, कः माम् आह्वयति इति पृष्टवान् सः। वदति एषः चित्रग्रीवः, अहं भवतः मित्रं चित्रग्रीवः आह्वयामि, आगच्छतु, वयं सर्वे जाले पतिताः स्मः, अस्माकं रक्षणं करोतु इति उक्तवान्। तदा हिरण्यकः बहिः आगतवान्, मित्रं दृष्टवान्, मित्रमिदानीं जाले बद्धः अस्ति, परिवारजनाः सर्वेपि जाले बद्धाः सन्ति। दृष्ट्वा अत्यन्तं खेदेन हिरण्यकः पृच्छति, का गतिः भवतः? हे मित्र, भवतः किमर्थम् एतादृशी गतिः आगता? तदा सः वदति, मित्र, जानन्नपि पृच्छति किल भवान्? एतादृशी स्थितिः आगता अस्ति, भवान् जानाति, जानन्नपि पृच्छन् अस्ति। दौर्भाग्यवशात् वयं सर्वे जाले पतिताः स्मः, भवान् कृपया अस्मान् इतः मोचयतु। अस्तु इति अङ्गीकरोति हिरण्यकः। झटिति चित्रग्रीवस्य मोचनार्थं, प्रथमं चित्रग्रीवस्य मोचनार्थं सः समीपमागत्य प्रयत्नं करोति। तदा चित्रग्रीवो, न तिष्ठतु, प्रथमं मम मोचनं न करणीयम्, अन्येषां करोतु, अनन्तरं मम करणीयम्। तदा एषः वदति, किमिदं? प्रथमं राजा, अनन्तरं प्रजा, अतः कस्य रक्षणं प्रथमं करणीयं? राज्ञः रक्षणं करणीयं। तत् कृत्वा अनन्तरम् अन्येषां रक्षणं करिष्यामि। सः वदति, हिरण्यकः, भवान् नीतिशास्त्रं न जानाति। राजधर्मः वदति, प्रथमं भृत्याः रक्षणीया, अनन्तरं महाराजस्य रक्षणं करणीयम्। चिन्तयतु, भवान् इदानीं प्रथमं मम रक्षणं कर्तुम् उद्युक्तः, तन्मध्ये एव भवतः दन्ताः भग्नाः भवन्ति, अन्यान् रक्षितुं न शक्नोति। तावता व्याधः समीपम् आगच्छति, सर्वान् गृह्णाति। अतः प्रथमम् अन्येषां रक्षणं करणीयम्, अनन्तरमेव मम रक्षणं करणीयम्। एषः एव राजधर्मः इति राजधर्मस्य पाठनं करोति। तद् श्रुत्वा हिरण्यकः अङ्गीकरोति।
तान् सर्वान् अपि सः मोचितवान्। तत्रान्तरे एते सर्वे कपोताः जालं स्वीकृत्य यदा आगताः, लघुपतनकः तत्सर्वं पश्यन् आसीत्। ते व्याधस्य हस्ते अपतित्वा एते सर्वे पलायिताः किल, एते कुत्र गच्छन्ति, किं करिष्यन्ति इति द्रष्टुमिच्छया सोऽपि एतेषां पृष्ठतः एव आगतवान् आसीत्। लघुपतनकः अत्र आगत्य सर्वं दृष्टवान्। एषः कथं तम् आहूतवान्, सः कथम् आगतवान्, कथं रक्षणं कृतवान्, कथं राजधर्मं बोधितवान्, सर्वमपि सः दृष्टवान् आसीत्। सः चिन्तितवान्, काकः लघुपतनकः, मया एतस्य हिरण्यकस्य मैत्री सम्पादनीया। एषः अत्यन्तं योग्यः अस्ति। अवसरे सते एषः मम अपि एतादृशं साहाय्यं कुर्यात्। अतः मया कथमपि एतस्य मैत्री सम्पादनीया इति सः निर्णयं कृतवान्। तन्मध्ये चित्रग्रीवः परिवारेण सह ततः निर्गतवान्, स्वीयं वासस्थानं गतवान्। एषः अत्र स्थित्वा इदानीं लघुपतनकः तेनैव क्रमेण हिरण्यकम् आहूतवान्। ओहो मित्र हिरण्यक आगच्छतु आगच्छतु इति आहूतवान्। हिरण्यकः श्रुतवान्, कस्य एषः कण्ठः अस्ति, एषः कण्ठः श्रुतपूर्वः नास्ति, कोऽपि अपरिचितः माम् आह्वयति। तदर्थं सः उक्तवान्, कः माम् आह्वयति, मम परिचयः नास्ति। सः उक्तवान्, अहं लघुपतनकः नाम काकः, भवतः मैत्रीम् इच्छामि, तदर्थम् आगतवान् अस्मि, मया सह स्नेहं करोतु। तदा हिरण्यकः वदति, कः भवान् काकः, भवान् काकः, अहमस्मि मूषिकः, भवान् भक्षकः, अहं भक्ष्यः अस्मि। भक्ष्य भक्षकयोः मैत्री भवति किम्? वस्तुतः अस्माकं वैरं भवति, परस्परवैरिणोः मैत्री कदापि न सम्भवति। सः वदति, न तथा नास्ति, भवितुमर्हति। एषः पुनः वदति, न, वैरं यदस्ति तद् द्विविधमस्ति वैरम्। एकं तु केनचित् निमित्तेन वैरम् उत्पन्नं भवति, केनचित् कारणेन। तद् निमित्तम् अपगतं चेत् वैरं शाम्यति। तादृशविधम् एकं वैरं। द्वितीयं विधं वैरं भवति जन्मना वैरं, जन्म प्रभृति वैरं भवति, तस्य अन्यत् किमपि कारणं नास्ति। यथा अहिनकुलयोः सर्पनकुलयोः जन्मना वैरं भवति, एवमेव मूषिक बिडालयोः तथा अस्ति, दीर्घावली अस्ति तत्र। एवं मम भवतः जन्मवैरमस्ति। तथापि एषः वदति, न तथा नास्ति, सर्वत्रापि किमपि कारणं भवति, चिन्ता करणीया नास्ति, अहं भवतः मैत्रीमेव इच्छामि। अस्तु, तर्हि अपि एवं कुर्मः, भवतः भयम् अस्ति चेत् एवं करोतु, भवान् भवदीये बिले एव तिष्ठतु, अहं दूरे वृक्षे तिष्ठामि, परस्परं सम्भाषणं कुर्मः। आवां सुभाषितगोष्ठीं कुर्वः, सुभाषितगोष्ठीं कृत्वा परस्परं सम्भाषणं कुर्मः। मम तावत् पर्याप्तं, भवतः तावत् सख्यं पर्याप्तं, तावदेव कुर्मः इति वदति। हिरण्यकः चिन्तयति, अस्तु इति चिन्तयित्वा अङ्गीकरोति। तौ द्वौ अनन्तरं दूरे उपविश्य सुभाषितगोष्ठीं कुरुतः। गच्छता कालेन तयोः मैत्री तावती दृढा अभवत् यत् सः मूषकः आगत्य अस्य काकस्य पक्षमध्ये उपवेष्टुम् अशक्नोत्। तथा तयोः मैत्री सञ्जाता। एवं मैत्री सम्प्राप्ता अस्ति, एषा मित्रसम्प्राप्तिः। इतः अग्रे अस्ति, अग्रिमां कथाम् अग्रे वदिष्यामि।